श्रीमन्नारायणीयम् अथ चतुर्थस्कन्धः षोडशं दशकं नरनारायणो अवतारः दक्षयागश्च दक्षो विरिञ्चितनयोथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावं यच्चन्मनि प्रमुदिता कृततूर्य घोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। श्रीकृष्ण शरणं मम सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। दैत्यन् सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः शक्रोधते शमतपोबल निस्सहात्मा दिव्यांगना परिवृतं प्रचिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्प मुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गज वसन्तसुराङ्गनावो मन्मासनन्त्विह जुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः मोहमापुः दत्तान् त्वया च जगृहुस्त्रपयैव सर्वासि गर्वशमनीं पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमशात् एवं प्रशान्तरमणीय तरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु दातुरतिलालनया रजोऽन्तो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धेशमर्थितमकः स तु कृत्तशीर्षो देवप्रसादितहरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं स त्वं प्रशान्तिकर पाहि मरुत्पुरेश। श्रीकृष्ण शरणं मम सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द